ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमस्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनुशृण्वन्नोतिभिस्सीदसाधनम् ॐ श्रीमहागणाधिपतये नमः। प्रणो देवी सरस्वती वाजेभिर्वाजनीवती धीनामवित्र्यवतु श्रीमहासरस्वत्यै नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। श्रीगुरुभ्यो नमः। हरिः ॐ। ॐ नमो भगवते रुद्राय। ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः विषेमदेवहितैर्यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ। अधात पञ्चाङ्गरुद्राणान्यासपूर्वकं च होमार्चनाभिषेकविधिं या आख्यास्यामः। ओङ्कारमन्तसंयुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं तस्मै ओङ्काराय नमो नमः। नमस्ते देवदेवेश नमस्ते परमेश्वर नमस्ते वृषभारूढनकाराय नमो नमः। ॐ भूर्भुवस्सुवः ॐ नमस्ते रुद्रमन्यव उतोतैषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुतते नमः। या तैषः शिवतमा शिवं बभूवते धनुः शिवाशरव्या या तव तया नो रुद्रमुडया। ॐ नमो भगवते रुद्राय नमो पूर्वाङ्गरुद्राय नमः। महादेवं महात्मानं महापातकनाशनं महापापहरं वन्दे मकाराय नमो नमः। ॐ भूर्भुवस्सुवः ॐ मं निधनपतये नमः निधनपदान्तिकाय नमः। ऊर्ध्वाय नमः ऊर्ध्वलिङ्गाय नमः। हिरण्याय नमः हिरण्यलिङ्गाय नमः। सुवर्णाय नमः सुवर्णलिङ्गाय नमः। दिव्याय नमः दिव्यलिङ्गाय नमः। भवाय नमः भवलिङ्गाय नमः। सर्वाय नमः सर्वलिङ्गाय नमः। शिवाय नमः शिवलिङ्गाय नमः। ज्वलाय नमः ज्वललिङ्गाय नमः। आत्माय नमः आत्मलिङ्गाय नमः। परमाय नमः परमलिङ्गाय नमः। एतत्सोमस्य सूर्यस्य सर्वलिङ्गस्थापयति पाणिमन्त्रं पवित्रम्। ॐ नमो भगवते रुद्राय मम ॐ दक्षिणाङ्गरुद्राय नमः। शिवं शान्तं जगन्नाथं लोकानुग्रहकारणं शिवमेकं परं वन्दे शिकाराय नमो नमः। ॐ भूर्भुवस्सुवः ॐ सिं अभयतु मृत्युरमृतन्न आगन्वैवस्वतो नो अभयं कृणोतु। परणं वनस्पतेरिवाविनः सीयतागुं रयः सशतान्नस्य श्रीपतिः। ॐ नमो भगवते रुद्राय सिं ॐ पश्चिमाङ्गरुद्राय नमः। वाहनं वृषभो यस्य वासुकी कण्ठभूषणं वामे शक्तिधरं वन्दे वकाराय नमो नमः। ॐ भूर्भुवस्सुवः ॐ वां प्राणानां ग्रन्थिरशिरुद्रो मा विशान्तकः तेनान्नेनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि। ॐ नमो भगवते रुद्राय वां ॐ उत्तराङ्गरुद्राय नमः। यत्र कुत्रस्थितं देवं सर्वव्यापिनमीश्वरं यन्लिङ्गं पूजये नित्यं यकाराय नमो नमः। ॐ भूर्भुवस्सुवः ॐ यं यो रुद्रो अग्नौ यो अप्सु यवोषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु। ॐ नमो भगवते रुद्राय यं ॐ ऊर्ध्वाङ्गरुद्राय नमः। ॐ भूर्भुवस्सुवः ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रप्रचोदयात्। संवर्ताग्नितटिप्रदीप्तकनकप्रस्पद्धितेजोमयं गम्भीरध्वनिसामवेदजनकं ताम्राधरं सुन्दरम् अद्देन्दुद्दितिलोलपिङ्गलजटाभारप्रबद्धोरगं वन्दे सिद्धसुरासुरेन्द्रनमितं पूर्वं मुखं शूलिनः। ॐ नमो भगवते रुद्राय नमः। ॐ पूर्वमुखाय नमः। ॐ भूर्भुवस्सुवः ॐ
अघोरेभ्योऽदघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः कालाभ्रभराञ्जनद्युतिनिपं व्यावृत्तपिङ्गेक्षणं कर्णोद्भासितभोगिमस्तकमणिप्रोद्गीर्णदंशाङ्कुरं सर्पप्रोतकपालसुक्तिसकलौ याकीर्णसच्चेकरं वन्दे दक्षिणमीश्वरस्य वदन् कुटिलं भ्रूभङ्गरौद्रं मुखं वन्दे दक्षिणमीश्वरस्य कुटिलभ्रूभङ्गरौद्रं मुखम् ॐ नमो भगवते रुद्राय मम ॐ दक्षिणमुखाय नमः ॐ भूर्भुवस्सुवः ॐ सिं सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्वमां भवोद्भवाय नमः प्रालेयाचिलमिन्दुकुन्दधवलं गोक्षीरपेण प्रभं भस्माभ्यक्तमनङ्गदेहदहनज्वालावलीलोचनं ब्रह्मेन्द्राधिमरुध्यनैस्तुतिपदैरभ्यच्युतं योगिभिः वन्देऽहं सकलं कलङ्करहितं स्थाणोर्मुखं पश्चिमम् ॐ नमो भगवते रुद्राय सिं ॐ पश्चिममुखाय नमः ॐ भूर्भुवस्सुवः ॐ वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकिरणाय नमो बलविकिरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः गौरं कुङ्कुमपङ्किलं शिथिलकं व्यापाण्डुगण्डस्थलं भ्रूविक्षेपकटाक्षवीक्षणरसः संसक्तकरुणोत्पलं स्निग्धं बिम्बफलाधरं प्रहसितं नीलालकालङ्कृतं वन्दे पूर्णशशाङ्कमण्डलनिभं वक्त्रं हरस्योत्तरम् ॐ नमो भगवते रुद्राय वां ॐ उत्तरमुखाय नमः ॐ भूर्भुवस्सुवः ॐ यं ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो व्यक्ताव्यक्तगुणेतरं परतरं षट्त्रिंशतत्त्वात्मकं तस्मादुत्तमतत्त्वमक्षरमिति ध्येयं सदा योगिभिः ओङ्कारादिसमस्त्रमन्त्रजनकं सूक्ष्मादिसूक्ष्मं परं शान्तं पञ्चममीश्वरस्य वदनं खव्यापि तेजोमयम् ॐ नमो भगवते रुद्राय यं ॐ ऊर्ध्वमुखाय नमः पूर्वे पशुपतिः पातु दक्षिणे पातु शङ्करः पश्चिमे पातु विश्वेशो नीलकण्ठस्तदोत्तरे ऐशान्यां पातु मां सर्वह्याग्नेय्यां पार्वतीपतिः नैऋत्यां पातु मां रुद्रो वायव्यान् नीललोहितः ऊर्ध्वे त्रिलोचनः पातु अधरायां महेश्वरः एताभ्यो दशदिग्भ्यस्तु सर्वतः पातु शङ्करः नारुद्रो रुद्रमच्चयेतो न्यासपूर्वकञ्जपहोमार्चनाभिषेकविधिं व्याख्यास्यामः या ते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तनुवासन्तमया गिरिशन्ताभिषाकशीः शिखायै नमः अस्मिन् महत्यर्णवेऽन्तरिक्षे भवा अधीतेषागुं सहस्रयोजने वदन्वानि तन्मसि शिरसे नमः सहस्राणि सहस्रशो ये रुद्रा अधिभूम्यां तेषागुं सहस्रयोजने वदन्वानि तन्मसि ललाटाय नमः अगुंसस्सुषिषद्वसुरन्तरिक्षसद्दोता वेदिशदतिधुर्धुरो नसतो नृषद्वरसदुतसब्जोमसदब्जा गोजारुतजा अद्रिजारुतं बृहतो भ्रुवोर्मध्याय नमः त्र्यम्बकयजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनानुत्योर्मुक्षीयममृतातु नेत्राभ्या नमः नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः सोऽध्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च कर्णाभ्या नमः मानस्तोके तनये मान आयुषिमानो गोषुमानो अश्वेषु रीरिषः वीरान्मानो रुद्रभामितो वधीर्हविष्मन्तो नमसा विधेमते नासिकाभ्या नमः अवतत्यदनुस्त्वगुं सहस्राक्षशतेषु ते निशीर्यचल्यानां मुखा शिवो नः सुमना भवामुखाय नमः नीलग्रीवासितिकण्ठाः सर्वा अधः क्षमाचराः तेषागुं सहस्रयोजने वदन्वानि तन्मसि कण्ठाय नमः नीलग्रीवासितिकण्ठा दिवगुं रुद्रा उपसृताः तेषागुं सहस्रयोजने वधन्वानि तन्मसि उपकण्ठाय नमः नमस्ते अस्त्वायुधाय नातताय दृष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने बाहुभ्यां नमः या ते हेतिर्मेडिष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा उपबाहुभ्यां नमः
परिनो रुद्रस्य हेतिर्तृणक्तु परित्वेषस्य दुर्मतिरघायोः अवस्थिरामगवद्यस्तनुष्वमीड्वस्तोकाय तनयाय मणिबन्धाभ्या नमः। ये तीर्थानि प्रसरन्तु शुकावन्तो निषङ्गिनः तेषागुं सहस्रयोजने वदन्वानि तन्मसि अस्ताभ्या नमः। सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः। भवे भवेनाति भवे भवस्व मां भवोद्भवाय नमः। अङ्गुष्ठाभ्या नमः। वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमो नमः कालाय नमः कलविकिरणाय नमो बलविकिरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः। तज्जनेभ्यः नमः। अघोरेभ्यो दघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। मध्यमाभ्यः नमः। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रप्रचोदयात्। अनामिकाभ्यः नमः। ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो कनिष्ठिकाभ्यः नमः। नमो हिरण्यवाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतयेऽम्बिकापतये उमापतये पशुपतये नमो नमः। करतलकरपृष्ठाभ्या नमः। नमो वक्किरिकेभ्यो देवानागुं हृदयेभ्यः हृदयाय नमः। नमो गणेभ्यो गणपतिभ्यश्च वो नमः। पृष्ठाय नमः। नमस्तक्षभ्यो रथकारिभ्यश्च वो नमः। कक्षाभ्या नमः। नमो हिरण्यवाहवे सेनान्ये दिशाञ्च पतये नमः। पार्श्वाभ्या नमः। विज्यं धनुक्कपद्धिनो विशल्यो बाणवागुम् उत अनेसन्नस्येषव आभुरश्च निषङ्गतिः जठराय नमः। हिरण्यगर्भः समवत्तताग्रे भूतस्य जातपतिरेक आसीत्। सदाधार पृथिवीं द्यामुते मां कस्मै देवाय हविषा विधेमानाभ्यै नमः। मीडिष्टमशिवतमशिवो नः सुमना भव परमे वृक्ष आयुधन्निधाय कृत्यं वसान आचर पिनाकं बिभ्रदागहीं कट्यै नमः। ये भूतानामधिपतयो विसिकाशक्कपद्दिनः तेषागुं सहस्रयोजने वदन्वानि तन्मसि गुह्याय नमः। ये अन्नेषु विविध्यन्ति पात्रेषु पिबतो जनानु तेषागुं सहस्रयोजने वदन्वानि तन्मसि अण्डाभ्या नमः। सचिरा जातवेद अक्षरं परमं पदं वेद नागुं शिर उत्तमं जातवेदसे शिरसि माता ब्रह्मभूर्भुवस्सुवरोम् अपानाय नमः। मानो महान्तमुतमानो अर्भकं मानभुक्षन्तमुतमानभुक्षितं मानो वदेप्यतरं मोतमातरं प्रिया मानस्तनुवो रुद्ररीरिषः भूरुभ्या नमः। एष ते रुद्रभागस्तञ्जस्वतेनावसेन परो मूजवतो ते ह्यवत तदन्वापिनाकहस्तकृत्तिवासाः जानुभ्या नमः। सगं सृष्टसि सोमपा बाहुषद्यो ऊर्ध्वधन्वा प्रतिहिता विरस्ता बृहस्पते परेदीया रदेन रक्षोहा मित्रागुम् अपबाधमानः जङ्गाभ्या नमः। विश्वम्भूतं भुवनं चित्रं बहुधा जातं जायमानं च यतो सर्वह्येष रुद्रस्तस्मै रुद्राय नमो अस्तु। गुल्पाभ्या नमः। ये पथां प्रतिरक्षय ऐलवृता युयुधः तेषागुं सहस्रयोजने वदन्वानि तन्मसि पादाभ्या नमः। अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिषको अहिगुश्च सर्वाञ्जम्भयन् सर्वाश्च यादुधान्यः कवचाय नमः। नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च उपकवचाय नमः। नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीरुषे अथो ये अस्य सत्त्वानो हन्तेभ्यो करन्नमः। नेत्रत्रयाय वौषटो प्रमुञ्च धन्वनस्त्वमुभयोरात्नियोज्यां याश्च ते हस्तैषवपराता भगवो वप अस्त्राय पटो ययेतावन्तश्च वो यागुंसश्च दिशो रुद्रावितस्तिरे तेषागुं सहस्रयोजने वदन्वानि तन्मसि इति दिग्बन्धः। ओं नमो भगवते रुद्रायै नमस्कारान्यसेतु। ओं मोज्ञै नमः नं नासिकायै नमः मों ललाटाय नमः भं मुखाय नमः गं कण्ठाय नमः वं हृदयाय नमः तें दक्षिणहस्ताय नमः रुं वामहस्ताय नमः द्राम्नाभ्ये नमः यं पादाभ्या नमः। सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः। भवे भवेनाति भवे भुवस्व मां भवोद्भवाय नमः। पादाभ्या नमः।
वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकिरणाय नमो बलविकिरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः ऊरुभ्या नमः अघोरेभ्योऽधघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः हृदयाय नमः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रप्रचोदयात् मुखाय नमः ईशानः सर्वविद्यानां ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो मोऽग्न्यै नमः ओम अस्य श्री हंसगायत्री स्तोत्रमहामन्त्रस्य आत्मा ऋषिः परमात्मा देवता अव्यक्तगायत्री छन्दः हंसगायत्री प्रसादसिद्ध्यद्दे हंसगायत्री जपे विनियोगः हंसाम् अंगुष्ठाभ्य नमः हंसीं तज्जनेभ्य नमः हंसो मध्यमाभ्य नमः हंसैं अनामिकाभ्य नमः हंसौं कनिष्ठिकाभ्य नमः हंसः करतलकरपृष्ठाभ्य नमः हंसां हृदयाय नमः हंसीं शिरसे स्वाहा हंसौं शिखायै वषटो हंसैं कवचाय हंसौं नेत्रत्रावषटो हंसहस्राय वटो भूर्भुवस्वरोमिददिग्बन्धः गमागमस्तं गमनादिशून्यं चिद्रूपदीपं तिमिरापहारं पश्यामि ते सर्वजनान्तरस्थं नमामि हंसं परमात्मरूपं देहो देवालयप्रोक्तो जीवो देवः सनातनः त्यजेदज्ञानिर्माल्यं सोऽहं भावेन पूजयेतु हंस हंस परमहंसः सोऽहं हंसः सोऽहं हंसः हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयात् हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयात् हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयात् हंस हंसेतु यो ब्रूयादंसो नाम सदाशिवः एवन्यासविधिं कृत्वा ततः सम्पुटमारवेत् ॐ भूर्भुवस्सुवः ॐ त्रातारविन्द्रपवितारमिन्द्रगुं हवे हवे सुहवगुं सोरमिन्द्रम् उवेनुचक्रं पुरोहोतमिन्द्रग्स्वस्ति नो मघवादात्विन्द्रः ॐ नमो भगवते रुद्राय ॐ पूर्वदिग्भागे इन्द्राय नमः ॐ भूर्भुवस्सुवः ॐ त्वन्नो अग्ने वरुणस्य विद्वान् देवस्य हेडो वयाचिष्ठाः यजिष्ठो वह्नितमस्सोऽशुचानो विश्वाद्वेषागुंसि प्रमुग्ध्यस्मतो ॐ नमो भगवते रुद्राय ॐ आग्नेयदिग्भागे अग्नये नमः ॐ भूर्भुवस्सुवः ॐ स्वगन्धपन्थामभयं कृणोतु यस्मिन्नक्षत्रे यमयेति राजा यस्मिन्नेनमभ्यषिञ्चन्त देवाः तदस्य चित्रगुं हविषाय जामा ॐ नमो भगवते रुद्राय ॐ दक्षिणदिग्भागे यमाय नमः ॐ भूर्भुवस्सुवः ॐ भं असुन्वन्तमयजमानमिच्छस्तेन स्येत्यान्तस्करस्यान्वेषीम् अन्यमस्मदिच्छसात इत्या नमो देवि निरृते तुभ्यमस्तु ॐ नमो भगवते रुद्राय भं ॐ निरृतदिग्भागे निरृतये नमः ॐ भूर्भुवस्सुवः ॐ गं तत्त्वायामि ब्रह्मणा बन्धमानस्तदा स आस्ते यजमानो हविर्भिः अहेडमानो वरुणे हवोदृशगं समान आयुप्रमोषीः ॐ नमो भगवते रुद्राय गं ॐ पश्चिमदिग्भागे वरुणाय नमः ॐ भूर्भुवस्सुवः ॐ वं आनो नियद्भ्यस्तनेभिरद्वरं सहस्रणेभिरुपयाहि यज्ञं वायो अस्मिन् हविषिमादयस्व यूयं पातस्वस्तिभिः सदा नः ॐ नमो भगवते रुद्राय ॐ वायवदिग्भागे वायवे नमः ॐ भूर्भुवस्सुवः ॐ ते वयगुं सोमौ व्रते तवामनस्तनोष बिभ्रतः प्रजावन्तो अशीमहि इन्द्राणि देवी सुभगा सुपत्नी ॐ नमो भगवते रुद्राय ते ॐ उत्तरदिग्भागे कुबेराय नमः ॐ भूर्भुवस्सुवः ॐ ऋं तमेश आनञ्जगतस्तस्तु षष्पतिं धियं जन्ममवसे होमये वयं पोषाणो यदा वेदसामसद्वृधे रक्षिता पायुरदब्धस्वस्तये ॐ नमो भगवते रुद्राय ॐ ईशान्यदिग्भागे ईशानाय नमः ॐ भूर्भुवस्सुवः ॐ द्राम् अस्मे रुद्रामेहना पर्वतासो वित्रहत्यैवरहूतौ शजोषाः
यः संसते स्तुवते धायि वज्र इन्द्रज्येष्ठा अस्माम् अवन्तु देवाः। ॐ नमो भगवते रुद्राय द्राम ॐ ऊर्ध्वदिग्भागे आकाशाय नमः। ॐ भूर्भुवस्सुवः ॐ यं स्योना पृथिवी भवान् वृक्षरा निवेशनी यच्चानः शर्म सप्रदाः। ॐ नमो भगवते रुद्राय यं ॐ अधोदिग्भागे पृथिव्यै नमः। ॐ भूर्भुवस्सुवः ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च त्रातारमिन्द्रमवितारमिन्द्रगुं हवे हवे सुहवगुं सोरमिन्द्रम् उवेनुचक्रं पुरोहोतमिन्द्रग्स्वस्ति नो मघवादात्विन्द्रः। नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। ॐ नमो भगवते रुद्राय ॐ पूर्वदिग्भागे लाटस्थाने इन्द्राय नमः। ॐ भूर्भुवस्सुवः ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। त्वन्नो अग्ने वरुणस्य विद्वान् देवस्य हेडो वयाच श्रेष्ठाः। यजिष्ठो वह्नितमस्सोऽशुचानो विश्वाद्वेषा गुंसि प्रमुग्ध्यस्मतो। नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। ॐ नमो भगवते रुद्राय ॐ आग्नेयदिग्भागे नेत्रस्थाने अग्नये नमः। ॐ भूर्भुवस्सुवः ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। सुगन्धः पन्थामभयं कृणोतु यस्मिन् नक्षत्रे यमयेति राजा। यस्मिन्नेनमभ्यषिञ्चन्त देवाः तदस्य चित्रकं हविषाय जामां। नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। ॐ नमो भगवते रुद्राय ॐ दक्षिणदिग्भागे कर्णस्थाने यमाय नमः। ॐ भूर्भुवस्सुवः ॐ भं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। असुन्वन्तमयजमानमिच्छस्तेन स्येत्व्यान्तस्करस्यान्वेषीम् अन्यमस्मदिच्च सातयित्या नमो देवि निरृते तुभ्यमस्तु। नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। ॐ नमो भगवते रुद्राय भं ॐ निरृतदिग्भागे मुखस्थाने निरृतये नमः। ॐ भूर्भुवस्सुवः ॐ गं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। तत्त्वायामि ब्रह्मणा वन्दमानस्तदा स आस्ते यजमानो हविर्भिः। अहेडमानो वरुणे हवो दृशकं समान आयुप्रमोषीः। नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। ॐ नमो भगवते रुद्राय गं ॐ पश्चिमदिग्भागे बाहुस्थाने वरुणाय नमः। ॐ भूर्भुवस्सुवः ॐ वं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। आनो नियद्यस्यतनेभिरद्दरं सहस्रणीभिरुपयाहि यज्ञं। वायो हस्मिन् हविषि मादयस्व यूयं पात स्वस्तिभिः सदा नः। नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। ॐ नमो भगवते रुद्राय ॐ वायवदिग्भागे नासिकास्थाने वायवे नमः। ॐ भूर्भुवस्सुवः ॐ ते नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। वयगुं सोमव्रते तवा मनस्तनोषु बिभ्रतः प्रजावन्तो अशीमहि इन्द्राणी देवी सुभगा सुपत्नीं। नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। ॐ नमो भगवते रुद्राय ते ॐ उत्तरदिग्भागे यत्रस्थाने कुबेराय नमः। ॐ भूर्भुवस्सुवः ॐ रुं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। तमीश आनञ्जगतस्तस्तु षष्पतिं धियं जन्ममवसे होमये वयं। पूषाणो यदा वेदसामसदृदे रक्षिता पायुरदब्धस्वस्तये। नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। ॐ नमो भगवते रुद्राय ॐ ईशान्यदिग्भागे नाभिस्थाने ईशानाय नमः। ॐ भूर्भुवस्सुवः ॐ द्रां
नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च अस्मे रुद्रा मेहना पर्वतासो पुत्रहत्यै बरहूतौ शजोषाः यः संसते स्तुवते धायि वज्र इन्द्रज्येष्ठा अस्माम् अवन्तु देवाः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय द्राम् ॐ ऊर्ध्वदिग्भागे मूर्धस्थाने आकाशाय नमः ॐ भूर्भुवस्सुवः ॐ यं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च स्योना पृथिविभवानुक्षरा निवेशनी यच्चानः शर्मसप्रदाः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय यं ॐ अधोदिग्भागे पादयोस्थाने पृथिव्यै नमः ॐ भूर्भुवस्सुवः ॐ अं विभुरसि प्रवाहनो रौद्रेणानीकेन पाहि मा आग्ने पिपुर्हि मा माहिगुंसीः ॐ नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरों शिखास्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ आं वह्निरसि हव्यवाहनो रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मा माहिगुंसीः ॐ नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरों शिरसि स्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ इं श्वात्रोषि प्रचेता रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मा माहिगुंसीः ॐ नमो भगवते रुद्राय इं ॐ भूर्भुवस्सुवरो मूर्ध्निस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ ईं तुदोषि विश्ववेदा रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मा माहिगुंसीः ॐ नमो भगवते रुद्राय ईं ॐ भूर्भुवस्सुवरो ललाटस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ उशिकसिकवीरौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मा माहिगुंसीः ॐ नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरों नेत्रयोस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ अंगारिरसिबंबारी रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मा माहिगुंसीः ॐ नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरों कर्णयोस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ रुं अवस्युरसितुवस्वा रौद्रेणानीकेन अवस्युरसितुवस्वां रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मा माहिगुंसीः ॐ नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरों मुखास्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ रूं चन्द्योरसिमार्जालीयो रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मा माहिगुंसीः ॐ नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरों कण्ठस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ रुं सम्राडसिकृशानो रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मा माहिगुंसीः ॐ नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरों बाहुस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ रूं परिषद्यो शिवमानो रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मा माहिगुंसीः ॐ नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरों हृदयस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ यें प्रतक्वासि नमस्वा रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मा माहिगुंसीः ॐ नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरों नाभिस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ ऐं असमृष्टोऽसि हव्यसूदो रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मा माहिगुंसीः ॐ नमो भगवते रुद्राय ऐं भूर्भुवस्सुवरों कटिस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ ऋतधामासि सुवर्ज्योति रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मा माहिगुंसीः ॐ नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरों ऊरुस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ ब्रह्मज्योतिरसितुवर्धामा रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मा माहिगुंसीः ॐ नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरों जानुस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ अजो ओस्येकपाद रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मा माहिगुंसीः ॐ नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरों जङ्गास्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ अहं
अहिरसि बुध्न्यो रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मा माहिगुंसीः ॐ नमो भगवते रुद्राय अहवों भूर्भुवस्वरों पादयोस्थाने रुद्राय नमः त्वगस्तिगतैः सर्वपापैः प्रमुच्यते सर्वभूतेष्वपराजितो भवति ततो भूतप्रेतपिशाचबद्धब्रह्म राक्षसयक्षयमदूतशाकिनी डाकिनी अग्निसर्पस्वापदशत्रुतस्करज्वराद्युपद्रवजोपघाता सर्वे ज्वलन्तं पश्यन्तु मां रक्षन्तु यजमानं रक्षन्तु सहकुटुम्बानां रक्षन्तु सर्वान् महाजनान् रक्षन्तु ॐ मनो ज्योतिर्षतामार्जं विच्छिन्नै यज्ञगुं संयमं ददातु या यष्टावसुसो निमसस्तथा सन्ददामि हविषा वृते मां बृहस्पतिस्तनितामिन्मन्नो विश्वे देव इहमादयन्तां गुह्याहि नमः अवो ओदग्निः समिदा जनानां प्रतिदेनुमिवायति मुषासं यह्वा इव प्रवयामुज्जिहाना प्रवानवस्य स्रतेनाकमच्चां नाभ्यै नमः अग्निर्मूर्धा देवः ककुत्पतिपृथिव्या अयम् अपागुं रेतागुं सजिन्वती हृदयाय नमः मूर्धानन्दिवो अरतिं पृथिव्या वै ईश्वानरमृताय जातमग्निं कविगुं सम्राजमदितिं जनानामासन्नापात्रं जनयन्त देवाः कण्ठाय नमः मर्माणि ते वर्मभिश्चादयामि सोमस्त्वा राजावृतेनाभिवस्ताम् उरोर्वरीयो वरिवस्ते अस्तु जियन्तं त्वामनुमदन्तु देवाः मुखाय नमः जातवेदा यदि वा पावकोऽसीं वैश्वानरो यदि वा वैद्युतोऽसीं सम्प्रजाभ्यो यजमानाय लोकम् ऊर्जं पुष्टिं ददद्भ्यावुस्वां शिरसे नमः ॐ ब्रह्मा आत्मन् वद सृजतां तदकामयतां समात्मना पद्येतिम् आत्मन्नात्मन् इत्यामन्त्रयता तस्मै दशमगुं हूतप्रत्यशृणोतु सदशहूतो भवतु दशहूतो हवै नामैषः तं वा एतं दशहूतगुं सन्तं दशहूतेत्याशिक्षते परोक्षेण परोक्षप्रियाय वहि देवाः आत्मन्नात्मन् इत्यामन्त्रयता तस्मै सप्तमगुं हूतप्रत्यशृणोतु स सप्तहूतो भवतु सप्तहूतो हवै नामैषः तं वा एतगुं सप्तहूतगुं सन्तं सप्तहूतेत्याशिक्षते परोक्षेण परोक्षप्रियाय वहि देवाः आत्मन्नात्मन् इत्यामन्त्रयता तस्मै षष्ठगुं हूतप्रत्यशृणोतु स षड्ढूतो भवतु षड्ढूतो हवै नामैषः तं वा एतगुं षड्ढूतगुं सन्तं षड्ढूतेत्याशिक्षते परोक्षेण परोक्षप्रियाय वहि देवाः आत्मन्नात्मन् इत्यामन्त्रयता तस्मै पञ्चमगुं हूतप्रत्यशृणोतु स पञ्चहूतो भवतु पञ्चहूतो हवै नामैषः तं वा एतं पञ्चहूतगुं सन्तं पञ्चहूतेत्याशिक्षते परोक्षेण परोक्षप्रियाय वहि देवाः आत्मन्नात्मन् इत्यामन्त्रयता तस्मै चतुर्दगुं हूतप्रत्यशृणोतु स चतुर्हूतो भवतु चतुर्हूतो हवै नामैषः तं वा एतं चतुर्हूतगुं सन्तं चतुर्हूतेत्याशिक्षते परोक्षेण परोक्षप्रियाय वहि देवाः तमब्रवीतो त्वं वै मेनेदिष्टगुं हूतप्रत्यस्रौषीः त्वयैनानाख्यातार इति तस्मान् हैनागश्चतुर्होतार इत्याचक्षते तस्मा आशुश्रूषपुत्रा नागुं हृदतमः नेदिष्टो हृदतमः नेदिष्टो ब्रह्मणो भवति एवं वेद आत्मने नमः ॐ येनेदं भूतं भुवनं भविष्यत् परिगृहीतममृतेन सर्वं येन यज्ञस्त्रायते सप्तहोता तन्मे मनस्सिव सङ्कल्पमस्तु येन कर्माणि प्रचरन्ति धीरायतो वाचा मनसा चारुयन्ति यस्थमितमनुसयन्ति प्रायणस्तन्मे मनस्सिव सङ्कल्पमस्तु येन कर्माण्यपशो मनीषिणो यज्ञे कृण्वन्ति वददेषु धीराः यदपूर्वै यक्षमन्तः प्रजानां तन्मे मनस्सिव सङ्कल्पमस्तु यत्प्रज्ञानमुत चेतो दृजश्च यज्ज्योतिरन्तरमृतं प्रजासु यस्मान्नृते किञ्चन कर्म क्रियते तन्मे मनस्सिव सङ्कल्पमस्तु सुषारदिरस्वानि वयन्मनुष्यान्ने नीयते भीषुभिर्वाजिन इव हृत्प्रतिष्ठं यदजिरञ्जिविष्टं तन्मे मनस्सिव सङ्कल्पमस्तु यस्मिन् रसः सामययोगं स यस्मिन् प्रतिष्ठारदनाभाविवाराः
यस्मिग्गश्चित्तगुं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यदत्तषष्टं त्रिशतगुं सुवीरैर्यज्ञस्य गुह्यन्नवनाभमाय्यं दश पञ्चत्रिगुंशतैर्यत्परं च तन्मे मनः शिवसङ्कल्पमस्तु यज्जाग्रतो दूरमुदैति दैवं तदु सुप्तस्य तदैवैति दूरङ्गमं ज्योतिषा ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु येनेदं विश्वं जगतो बभूव ये देवापि महतो जातवेदाः तदेवाग्निस्तमसो ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु येन द्यौ पृथिवी चान्तरिक्षं च ये पर्वता प्रदिशो दिशश्च येनेदं जगद्व्याप्तं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु ये मनोहृदये च देवा ये दिव्या आपो ये सूर्यरश्मिः ते श्रोत्रे चक्षुषे सञ्चरन्तं तन्मे मनः शिवसङ्कल्पमस्तु अचिन्त्यं च प्रमेयं च व्यक्ताव्यक्तपरं च यतो सूक्ष्मतरं ज्ञेयं तन्मे मनः शिवसङ्कल्पमस्तु एकाच दशशतं च सहस्रं चायुतं च नियुतं च प्रयुतं चाद्भुतं च न्यद्भुतं च तन्मे मनः शिवसङ्कल्पमस्तु एकाच दशशतसहस्रं चायुतं च नियुतं चाद्भुतं ये पञ्चादशशतगुं सहस्रमयुतं यद्भुतं च ते अग्निशित्तेष्टकास्तगुं शरीरं तन्मे मनः शिवसङ्कल्पमस्तु वेदाहमेतं पुरुषं महान्तमादित्यवर्णं तमसः परस्तात् यस्य योनिं परिपश्यन्ति धीरास्तन्मे मनः शिवसङ्कल्पमस्तु यस्त्यैतं धीराः पुनन्ति कवयो ब्रह्माणमेतं त्वा वृणुतमिन्दुं स्थावरं जङ्गमं दौराकाशं तन्मे मनः शिवसङ्कल्पमस्तु परात् परतरं चैव यत्पराश्चैव यत्परं यत्परात् परतो ज्ञेयं तन्मे मनः शिवसङ्कल्पमस्तु परात् परतरो ब्रह्मा तत्परात् परतो हरिः तत्परात् परतो दीशस्तन्मे मनः शिवसङ्कल्पमस्तु या वेदादिषु गायत्री सर्वव्यापी महेश्वरी ऋग्यजुस्सामादर्वैश्च तन्मे मनः शिवसङ्कल्पमस्तु यो वै देवं महादेवं प्रयथ प्रणवः शुचिः यः सर्वे सर्ववेदैश्च तन्मे मनः शिवसङ्कल्पमस्तु प्रयत प्रणवोङ्कारं प्रणवं पुरुषोत्तमम् ओङ्कारं प्रणवात्मानं तन्मे मनः शिवसङ्कल्पमस्तु योऽसौ सर्वेषु वेदेषु पठ्यते एह्यज ईश्वरः अकायो निर्गुणो ह्यात्मा तन्मे मनः शिवसङ्कल्पमस्तु गोभिर्जिष्टं धनेन ह्यायुषा च बलेन च प्रजया पशुभिः पुष्कराक्षं तन्मे मनः शिवसङ्कल्पमस्तु त्र्यम्बकयजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धना मृत्योर्मुक्षीयममृतात् तन्मे मनः शिवसङ्कल्पमस्तु कैलासशिखरे रम्ये शङ्करस्य शिवालये देवतास्तत्र मोदन्ते तन्मे मनः शिवसङ्कल्पमस्तु कैलासशिखरावासं हिमवद्गिरिकन्यकां नीलकण्ठं त्रिनेत्रं च तन्मे मनः शिवसङ्कल्पमस्तु विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो हस्तमुत विश्वतस्पात् सम्बाहुभ्यान्नमतिसम्पतत्रैर्द्या वा पृथिवी जनयन् देव एकस्तन्मे मनः शिवसङ्कल्पमस्तु चतुरो वेदानधीत सर्वशास्त्रमयं विदुः इतिहासपुराणान् तन्मे मनः शिवसङ्कल्पमस्तु मानस्तोकेतनये मान आयुषि मानो गोषु मानो अश्वेषु रीरिषः वीरान्मानोर्द्रभावितो वदीर्हविष्मन्तो नमसा विधेमते तन्मे मनः शिवसङ्कल्पमस्तु मानो महान्तमुतमानो अर्भकं मानमुक्षन्तमुतमानमुक्षितं मानो वधे पितरं मोतमातरं प्रिया मानस्तनुवो रुद्रं रीरिषस्तन्मे मनः शिवसङ्कल्पमस्तु ऋतगुं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमस्तन्मे मनः शिवसङ्कल्पमस्तु कद्रुद्राय प्रचेतसे मीडुष्टमाय तव्यसे ओचेमचन्तमगुं हृदे सर्वो ह्ये श्रुद्धस्तस्मै रुद्राय नमो अस्तु तन्मे मनः शिवसङ्कल्पमस्तु ब्रह्मजज्ञानं प्रथमं पुरस्ताद्विसीमतः सुरुसो वेन आवह सबुद्ध्निया उपमा अस्य विष्टाः सतश्च योनिमसतश्च विवस्तन्मे मनः शिवसङ्कल्पमस्तु
यः प्राणतो निमिषतो महित्वैकयद्राजा जगतो बभूव य ईशे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विदेम तन्मे मनस्सिव सङ्कल्पमस्तु या आत्मदा बलदा यस्य विश्व उपासते पशुशय्यस्य देवाः यस्य छायामृतै यस्य मृत्युः कस्मै देवाय हविषा विदेम तन्मे मनस्सिव सङ्कल्पमस्तु यो रुद्रो अग्नौ यो अप्सु य ओषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तन्मे मनस्सिव सङ्कल्पमस्तु गन्धद्वारान्तरादर्शा नित्यपुष्टाङ्करीषिणीं ईश्वरेऽहं सर्वभूतानां तामियोपह्वये श्रियं तन्मे मनस्सिव सङ्कल्पमस्तु नमकञ्चमकञ्चैव पुरुषोक्तञ्च यद्विदुः महादेवं च तत्तुल्यं तन्मे मनस्सिव सङ्कल्पमस्तु यदगुं शिवसङ्कल्पगुं सदा ध्यायन्ति ब्राह्मणाः ते परं मोक्षं गमिष्यन्ति तन्मे मनस्सिव सङ्कल्पमस्तु ओं नमो भगवते रुद्राय शिवसङ्कल्पगुं हृदयाय नमः ओं सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपातुं स भूमिं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतैयच्च भव्यम् उतामृतत्तः शेषाणः यदन्नेनातिरोहति एतावानस्य महिमा अतो जायागुश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्ववदैत्पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वङ्ग्यक्रामतो सहस्रनानसने अभिं तस्माद् विराडजायता विराजो अधिपूरुषः स जातो अत्यरिच्यता पश्चात् भूमिमधो पुरः यत्पुरुषेण हविषा देवायज्ञमतन्वता वसन्तो अस्यासीदाज्यं ग्रीष्म यद्मस्य रद्धविः सप्तास्यासन् परिधयः तिस्सप्तसमिधः कृताः देवायज्ञं तन्वानाः अबध्नन् पुरुषं पशुं तैयज्ञं वरीषि प्रोक्षन्नो पुरुषं जातमग्रतः तेन देवा अयजन्ता साध्या ऋषयश्च ये तस्मादिज्ञाः सर्वहुतः संहृतं वृषदाज्यं पशुगुस्तागुश्चक्रे वायुव्यानो आरण्यान् ग्राम्याश्च ये तस्मादिज्ञाः सर्वहुतः ऋचः सामानि जज्ञिरे चन्दागुं च जज्ञिरे तस्मात् यजस्तस्मादजायतां तस्मादस्वा अजायन्त एके चोभयादतः गावो हजज्ञिरे तस्मात् तस्माज्जाता अजावयः यत्पुरुषं यददुः कथिताव्यकल्पयन्नु मुखं किमस्य कौ बाहु कावूरूपाधा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः ऊरू तदस्य द्वैस्यः पद्यागुं शूद्रौ अजायतां चन्द्रमा मनसो जातः चक्षो सूर्यो अजायतां मुखादिन्दश्चाग्निश्च प्राणाद्वायुरजायताम् नाभ्या आसीदन्तरिक्षं शीर्ष्णोऽध्यौ समवर्ततां पद्भ्यां भूमिर्दिशश्रोत्रातु तथा लोकागुम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन् यदास्ते धाता पुरस्ताद्यमुदा जहारा चक्रप्रविद्वान् प्रदिशश्च तस्रः तमेवं विद्वानमृतः भवति नान्यपन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् तेहनाकं महिमानस्सचन्ते यत्र पूर्वे साध्या सन्ति देवाः ओं नमो भगवते रुद्राय पुरुषोक्तगुं शिरसे स्वाहा ओम अद्य सम्भूत पृथिवीर्षाच्च विश्वकर्मणः संवर्तताधिं तस्य त्वष्ठा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृतः भवति नान्यपन्था विद्यते यनायां प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीरा पर्यानन्ति योनिं मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्यः तपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋचाय ब्राह्मये ऋचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वसे ह्रीश्चते लक्ष्मीश्च पत्न्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अस्मिनव्यात्तम् इष्टं मनिषाणा अमुं मनिषाणा सर्वं मनिषाणाम्
ఓం నమో భగవతే రుద్రాయ ఉత్తరనారాయణగుం శిఖాయై వషటో ఓం ఆశుశిశానో వృషభో నయుద్నో ఘనాఘనః క్షోభనదశదశనీనాం సంక్రందనో నిమిష ఏకవేరస్య తగుం సేనా అజయः సాకమింద్రః సంక్రందనేన నిమిషేన జిష్ణునా యుత్కారేణ దుశ్యవనేన దృష్ణునా తదింద్రేణ జయత సహద్వైయుధో నరహిషు హస్తేన వృష్ణాం సహిషు హస్తై సనిసర్ంగిభిర్వసే సగ్గుస్సష్టా సయుధ ఇంద్రో గణేన సగం సృష్టసి స్వమపా బాహుషద్యోర్ధ్వదన్వా ప్రతిహితాభిరస్తాం బృహస్పతే పరిదీయారదేన రక్షోహామిత్రాగుం అపబాధమానః ప్రభంజన్ సేనా ప్రవృణో యుధా జయన్నస్మాకమేధ్యవితారధానాం గోత్రవిదం గోవిదం వజ్రబాహుం జయంతమజ్ఞప్రముణంతమోజసాం యమగుం సజాత అనువీరయద్వమింద్రగుం సకాయోనుసగుం రవద్భం బలవిజ్ఞాయస్తవిరప్రవీరः సహస్వాన్ వాజీ సహమానవుగ్రహాం అభివీరో అభిసత్వా సహోజా జైత్రవింద్రదమాతిష్టగోవితో అభిగోత్రాన్ని సహసాగాహమానో దాయో వీరస్య తమన్యురింద్రః దుశ్చవనప్రతనాషాఢయుధ్యోస్మాకగుం సేన అవతు ప్రయుస్సు ఇంద్ర ఆసాన్నేతా బృహస్పతిర్దక్షిణా యజ్ఞపురయేతు సోమః దేవసేనానామభిభంజతీనాం జయంతీనాం మరుతో యంత్వగ్రే ఇంద్రస్య వృష్ణో వరుణస్య రాజ్ఞాదిత్యానాం మరుతాగుం శబ్దవుగ్రం మహామనసాం భువనచ్చవానాం ఘోషో దేవానాం జియతాముదస్తాతుం अस्माकमिन्दः समृतेषु द्वचेष्वस्माकय्या इषवस्ता जयन्तु अस्माकं वीरा उत्तरे भवन्तु स्मानुदेवा अवताहवेषु उद्दर्शयमगवन्नायुधान्युः मामकानां महागुंसीम् उद्वृत्रहन् वाजिनान् युद्रदानां जयतामेतु कोशः उपप्रेतजेता नरस्थिरा वस्सन्तु बाहवः इन्द्रो वस्यर्म यच्चत्तना दृश्या यदा सताम् अवसुष्टा परापरशरव्ये ब्रह्मसगुंसितां गच्छामित्रान् प्रविशमैषां कञ्चनोच्छिषः मर्माणि ते वर्णभिश्चादयामि सोमस्त्वा राजावृतेनाभिवस्ताम् उरोर्वरीयो वरिवस्ते अस्तु जयन्तं त्वामनुमदन्तु देवाः यत्र बाणाः सम्पतन्ति कुमारा विशिखा इव इन्द्रो नस्तत्र पुत्रः विश्वः शर्म यच्छतु असुरा न जयन्तदप्रतिरदस्या प्रतिरदत्तं यदप्रतिरदं द्वितीयो होतान् वाहा प्रत्येव तेन यजमानो भ्रातृव्यां जयत्यदो अनविजितमेवाभिजयति दशच्चं भवति दश अक्षरा विराज्येमौ लोकौ उद्धृता वनयोर्लोकयोर्विधृतयाम् अदो दश अक्षरा विराडन्नं विराज्येवान्नाध्ये प्रतिष्ठत्यस दिववा अन्तरिक्षमिन्तरिक्षद्वाग्निद्रमाग्निद्रे ओं नमो भगवते रुद्राय आशस्सिशानु अप्रतिरथं कवचायहम् ओं प्रतिपूरुषमेककपाला निर्वपत्येकमतिरिक्तय्यावन्तो गृह्य अस्मभ्येकं मस्तेभ्यं कर्मद्येम् ओं प्रतिपूरुषमेककपाला निर्वपत्येकमतिरिक्तय्यावन्तो गृह्य अस्मस्तेभ्यः कमकरं पशूनागुं शर्मासि शर्म यजमानस शर्म मे यच्चैक एव रुद्रो न द्वितीयाय तस्त आकुस्ते रुद्रपशस्तञ्जुषस्त्वेषते रुद्रभागः सहस्रस्राम्बिकया तञ्जुजस्व भेषजङ्गवेश्वाय पुरुषाय भेषजमदो अस्मभ्यं भेषजगुंसु भेषजयदासतीं सुगं मेषाय मेष्या अव आम्बरुद्रमदिमह्यवदेवन्त्रयम्बकं यदानश्रेयसक्करद्यदानो वशसक्करद्यदानः पशुमतक्करद्यदानो व्यवसाय आतो त्रयम्बकयजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धना मृत्योर्वक्षीयमामृता आतु येष ते रुद्रभागस्तञ्जस्वतेनावसेन परो मूजवतो ते ह्यवत तदन्वापि नाकहस्तकृत्तिवासाः प्रतिपूरुषमेककपाला निर्वपति जाता एव प्रजा रुद्रा निर्वधयते एकमतिरिक्तं जनिष्यमाना एव प्रजा रुद्रा निर्वधयते एककपाला भवन्ति एकधैव रुद्रं निर्वधयते नाभिघारयति यदभिघारयेतु अन्तर्वचारुणगुं रुद्रं कुर्यात् एकोन्मुखेन यन्ति
तद्विरुद्रस्य बागधेयं यमान् दिशयन्ति एषा वै रुद्रस्य दिक् स्वायामेव दिशि रुद्रं निर्वदयते रुद्रो वा अपसुकाय आहुत्यै नातिष्ठताम् असौ ते पशुरिति निर्दिशेद्यं दृश्यात् यमेव द्वेष्टि तमस्मै पशुन्निर्दिशति यदि न द्विष्यातु आकुष्टे पशुरिति ब्रूयात् न ग्राम्यान् पशून् हिनस्ते नारण्यान् चतुष्पदे जुहोति येष वा अग्नीनां षड्वीषो नाम अग्निवत्येव जुहोति मध्यमेन पर्णेन जुहोति सृग्वेष अधो खलु अन्तमेनैव होतव्यम् अन्तत एव रुद्रं निर्वदयते एष ते रुद्रभागः सहस्रस्राम्बिकयेत्याह शिरद्वा अस्याम्बिका स्वसां तया वा येष हिनस्ति यगुं हिनस्ति तयैवैनगुं सहसमयति बिहजङ्गवयित्याह यावन्त एव ग्राम्या पशवः तेभ्यो बिहजं करोति अव आम्बरुद्रमधिमहीत्याह आशिषमे वैतामास आस्ते त्र्यम्बकैजामह इत्याह मृत्योर्मुक्षीयमामृतादिति वा वै तदाह उत्किरन्ति भगस्य लीप्सन्ते मूते कृत्वा सजन्ति यदा जनय्यते वसं करोति तादृगेव ततो एष ते रुद्रभाग इत्याह निरवत्यै अप्रतीक्षमायन्ति अभः परिषिञ्चति रुद्रस्यान्तर्हित्यै प्रवायेते अस्मान् लोकाच्यवन्ते ये त्र्यम्बकैश्चरन्ति आदित्यं चिरुं पुनरेत्य निर्वपति यं वा अदितिः अस्यामेव प्रतितिष्ठन्ति बिभ्राट् बृहत् पिबत सोम्यै मद्वायुर्ददद्यज्ञपता विहृतं वातजूतो यो अभिरक्षतित्मना प्रजा पुपोष पुरुदा विराजति ओ नमो भगवते रुद्राय प्रतिपूरुषं बिभ्राडिति नेत्रत्रयाय वौषट् ॐ त्वमग्ने रुद्रो असुरो मवो दिवस्त्वगं सद्दो मारुतं पृक्ष ईशिषे त्वं वातैररुणैर्याशङ्गयस्त्वं पूषा विदतपाशिनुत्मना आवो राजानमद्रसृद्रगुं होतारगुं सत्यजगुं रोदस्योः अग्निं पुरातनयित्नो रचित्ताद्धिरण्यरुमं महसे कृणत्वम् अग्निर्होतानि ससादाय जीयानुपस्ते मातुस्सुरबाहुलोके युवा कविपुरनिष्ठरुता वा दत्ता कृष्णीनामुतमध्ययुद्धः साद्दीमकद्देववीतिन्नो अद्य यज्ञस्य जिह्वामविदामगुह्यां स आयुरागासुरभिर्वसानो भद्रामकद्देवहूतिन्नो अध्याम् आक्रन्ददग्निस्तनयन्यवद्योः क्षामारेरिहद्विरुदः समञ्जन् सद्यो जज्ञानो विहेमिद्यो अक्यदारोदसी भानुना भात्यन्तः त्वे वसूनि पूर्वनीकहोतर्दोषावस्तोरेरिरे यज्ञिया सह क्षाम्य विश्वा भुवनानि यस्मिन् सगुं सौभगानि ददरे पावके तुभ्यन्ता अङ्गिरस्तम विश्वा आश्रुक्षितय पृथको अग्ने कामाय ये मिरे अस्यामतङ्गमग्ने तवोत्यस्यामरयुगुं रयुवः सुवीरम् अस्याम वाजमभिवाजयन्त्योऽस्यामद्युम्नमजराजरन्ते श्रेष्ठैयविष्टभारताग्नेऽद्युमन्तमाभरां वसो पुरुस्पृहगुं रयिं सस्वितानस्तन्यतो रोचनस्त अजरेभिर्नादद्भिर्यविष्टः यः पावकपुरुतमः पुरोनिपृदोन्यग्निरुणयाति पर्वन्नो आयुष्टे विश्वतो दददयमग्निर्वरेण्यः पुनस्ते प्राण आयति परायक्ष्मगुं सुवामिते आयुर्दा अग्ने हविषोषुषाणो घृतप्रतीको घृतयो निरेधे घृतं पीत्वा मधुचारुगव्यं पितेव पुत्रमविरक्षिताधिमं तस्मै ते प्रतिहर्यतो जातवेदो विशर्षणे अग्ने जनामिषुष्टितिं देवस्परिप्रथमं जज्ञे अग्निरस्मद्वितीयं परिजातवेदाः तृतीयमप्सृणर्मणा अजस्रमिन्दान येनञ्जरते स्वादीं शुचिपावकवन्द्योऽग्ने बृहद्भिरोचसे त्वं घृतेभिराहुतः दृशानो रुक्मप्रियावद्यौ दुर्दर्शमायुश्रिये रुचाणः अग्निरमृतो अपवद्वयोभिर्यदेनन्द्यौरजनयः सुरेताः आयदिशे नृपतिन्ते जानुसुशिरेतो निशक्तिं द्यौरभीके अग्निशब्दमणवद्ययुवानग्गस्वोदयं जनयः सोदयच्चां स तेजीयसा मनसा त्वोत उत शिक्षस्वत्यस्य शिक्षोः
अग्नेरायो नृतमस्य प्रभूतो भूयामते सुष्टुतयश्च वस्वः अग्ने सहन्तमामरद्युम्नस्य प्रासहारयिं विश्वायच्चर्षणीरभ्यासा वाजेषु सा सहतु तमग्ने पृतना सहगुं रयुगुं सहस्व आभरां त्वगुं हि सत्यो अद्भुतो दाता वाजिस्य गोमतः वक्षान्नाय वशान्नाय सोमपृष्ठाय वेदसे सोमैर्विदेयमाग्नये वद्माहि शोणु अस्यद्मसद्वा चक्रे अग्निर्जनुषाज्यमान्नं सत्वन्नवोर्जसनवोर्जं दाराजेवजेर्वृक्षेक्षेष्यन्तः अग्न आयोगिंसि पवस आसुवोर्जमि सञ्चनः आरे बाधस्वदुच्छुनाम् अग्ने पवस्वस्वप अस्मे वच्छस्सु वीर्यं ददत्पोषगुं रयिं मयीम् अग्ने पावकरुहिषा मन्द्रया देव जिह्वया आदेवान् वक्षि यक्षिषां सनः पावकदीदिवोऽग्ने देवागुम् इहावहाम् उपयज्ञगुं हविश्चनः अग्निः शुचिवृधतमः शुचिर्विप्रः शुचिकविः शुचिरोचत आहूतः उदग्ने शुचयस्तव शुक्रा भ्राजन्त ईरते तव ज्योतिगुष्यच्छयः ॐ त्वमग्ने रुद्रो असुरो महो दिवः त्वगुं सिद्धो मारुतं पृक्ष ईशिषे त्वं वातैररुणैर्यासि सङ्गयः त्वं पूषा विदतपाशिनुत्मनां देवा देवेषु श्रयद्दं प्रथमा द्वितीयेषु श्रयद्दं द्वितीयास्तृतीयेषु श्रयद्दं तृतीयाश्चतुर्देषु श्रयद्दं चतुर्दा पञ्चमेषु श्रयद्दं पञ्चमा षष्ठेषु श्रयद्दं षष्ठा सप्तमेषु श्रयद्दं सप्तमा अष्टमेषु श्रयद्दं अष्टमा नवमेषु श्रयद्दं नवमा दशमेषु श्रयद्दं दशमा एकादशेषु श्रयद्दं एकादश द्वादशेषु श्रयद्दं द्वादश त्रयोदशेषु श्रयद्दं त्रयोदश चतुर्दशेषु श्रयद्दं चतुर्दश पञ्चदशेषु श्रयद्दं पञ्चदश षोडशेषु श्रयद्दं षोडश सप्तदशेषु श्रयद्दं सप्तदश अष्टादशेषु श्रयद्दं अष्टादश एकान्नविगुंसेषु श्रयद्दं एकान्नविगुंसा विगुंसेषु श्रयद्दं विगुंसा एकविगुंसेषु श्रयद्दं एकविगुंसा द्वाविगुंसेषु श्रयद्दं द्वाविगुंसास्त्रयोविगुंसेषु श्रयद्दं त्रयोविगुंसा चतुर्विगुंसेषु श्रयद्दं चतुर्विगुंसा पञ्चविगुंसेषु श्रयद्दं पञ्चविगुंसा षड्विगुंसेषु श्रयद्दं षड्विगुंसा सप्तविगुंसेषु श्रयद्दं सप्तविगुंसा अष्टाविगुंसेषु श्रयद्दं अष्टाविगुंसा एकान्नत्रिगुंसेषु श्रयद्दं एकान्नत्रिगुंसास्त्रिगुंसेषु श्रयद्दं त्रिगुंसा एकत्रिगुंसेषु श्रयद्दं एकत्रिगुंसा द्वात्रिगुंसेषु श्रयद्दं द्वात्रिगुंसास्त्रयस्त्रिगुंसेषु श्रयद्दं देवास्त्रिरेकादशास्त्रिस्त्रयस्त्रिगुंसाः उत्तरे भवता उत्तरवर्त्मानवत्तरसत्त्वानः यत्कामयिदं जुहोमि तन्मे समृध्यतां वयज्ञस्यामपतयोरयीनाम् ॐ भूर्भुवस्व स्वाहा ॐ नमो भगवते रुद्राय त्वमग्ने शतरुद्रीयम् इति अस्त्राय पटो भूर्भुवस्सुवरोमिति दिग्बन्धः ॐ हगुंसुषिषद्वसुरन्तरिक्षसद्दोता वेति च तद्दुर्धुरो न सतो नुषद्वरसतब्जो मसदब्जा गोजारुतजा अद्रिजारुतं बृहतो प्रतद्विष्णुस्तवते वीर्यायां मृगो न भीमकुचरो गिरिष्टाः यस्योर्षुस्त्रिषु विक्रमणेषु अधिक्षियन्ति भुवनानि विश्वां त्र्यम्बकयजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धना मृत्योर्मुक्षीयवामृता आतु तस्सवितुर्वृणीमहे वयं देवस्य भोजनं श्रेष्ठगुं सर्वदातमं तुरम्भगस्य धीमहि विष्णुर्योनिं कल्पयतु त्वष्टा रूपाणि पिगुंसतु आशिञ्चतु प्रजापतिः दाता गर्भं ददातु ते ॐ हिरण्यगर्भः समवर्तताग्रे भूतस्य जातः पतिरेक आसीत् सदाधार पृथिवीं द्यामुते मां गस्मै देवाय हविषा विधेम वरसा नमः ॐ यप्राणतो निमिषतो महित्वैकयद्राजा जगतो बभूव य ईशे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विधेम शिरसय नमः ॐ ब्रह्मज्ञानं प्रथमं पुरस्ताद्विसीमतः सुरसो वेन आवहां
सबुद्निया उपमा अस्य विष्टाः सतश्च योनिमसतश्च विवहा दृष्ट्या नमः ॐ महीध्यौ पृथिवी च न यमै यज्ञं मिमिक्षतां विपृता नो बरीमभिः मनसा नमः ॐ उपस्वासे पृथिवीमुतध्यां पुरुत्रा ते मनुतां विष्टितं जगतो सदुन्दुभे सजूरिन्द्रेण देवैर्दोराद्दवीयो अपसेदशत्रूणो वचसा नमः ॐ अग्नेनय सुपदाराये अस्मान् विश्वानि देववयुनानि विद्वान् योधिस्मज्जुहुराणमेनो भूयिष्ठान्तेन मुक्तिं विधेम पद्भ्या नमः ॐ याते अग्ने रुद्रयातनोस्तया नः पाहि तस्या आस्ते स्वाहा याते अग्नेयासया रजासया हरासया तनुर्वरशिष्ठा गह्वरेष्टोऽग्रं वचो अपावधीं त्वेषं वचो अपावधीगुं स्वाहा कराभ्या नमः ॐ यमै यमप्रस्तरमाहि सेदाङ्गिरोभिः पितृभिः संविधानः आत्वा मन्त्र आकवशस्तावहं त्वेनाराजन् हविषा मादयस्व कर्णाभ्या नमः उरसा शिरसा दृष्ट्या मनसा वचसा तदा पद्भ्यां कराभ्यां प्रणामोऽष्टाङ्गमुच्यते।